हरिः ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 29तमदिनम्। अस्तु, अग्रिमश्लोकः द्वितीयाध्यायस्य 37तमश्लोकः। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। पदच्छेदः। हतः वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। अत्र हतो वा विसर्गस्य गुणादेशः, पुनः स्वर्गं जित्वा अनुस्वारादेशः, ततः परं तस्मादुत्तिष्ठ जष्ट्वसन्धिः। अस्तु, अग्रे पदपरिचयः। हतः मृतः इति अर्थः। प्राप्स्यसि आप्स्यसि इति अर्थः। पुनः स्वर्गं जित्वा जयं कृत्वा इति। भोक्ष्यसे भोगं करिष्यसि अथवा अनुभविष्यसि इति तत्र अर्थः। महीम् इमां भूमिम् इमां पृथ्वीम् इति अर्थः। तस्मात् उत्तिष्ठ कौन्तेय कुन्तिपुत्र and युद्धाय कृतनिश्चयः। कृतनिश्चयः कृतः निश्चयः येन सह इति कृतनिश्चयः बहुव्रीहि समासः। येन निश्चयः कृतः सः कृतनिश्चयः। इदानीम् अन्वयः। हे कौन्तेय, हतः वा स्वर्गं प्राप्स्यसि जित्वा वा महीं भोक्ष्यसे। यदि मृतः भवति चेत् तर्हि स्वर्गः भवति भवतः। जित्वा वा महीं भोक्ष्यसे। यदि जयं प्राप्स्यसि तर्हि पृथ्वीम् अनुभविष्यसि इति अर्थः। ततः परं स्वर्गप्राप्तिः भवति इति। पुनः तस्मात् अतः युद्धाय कृतनिश्चयः उत्तिष्ठ। युद्धं कर्तुं निश्चयं कृत्वा उत्तिष्ठ इति अत्र उच्यते। अत्र हतो वा स्वर्गं अत्र अयं सरलः अर्थः। अत्र पूर्वं पश्यामश्चेत् कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः इत्ययं श्लोकः अस्माभिः दृष्टः। तत्र किम् उक्तम् अर्जुनेन इति पश्यामः चेत् वयं न जानीमः अत्र युद्धे अस्माकं जयः भवति वा अजयः भवति वा इति वयं न जानीमः। अतः तत्र किं श्रेयस्करं किम् उत्तमं भवति भवानेव वदतु इति सः तत्र पृष्टवान्। तस्य उत्तरम् अत्र भवति। किम् इति? यदि हतः चेत् भवान् तदानीं स्वर्गं प्राप्नोति। यदि युद्धे जयः प्राप्यते तर्हि पृथ्वीम् अनुभविष्यसि। अतः द्विधा अपि लाभः एव तव इति अत्र उच्यते। अतः तत्र भ्रमः मास्तु। अत्र जयः भवति वा अजयः भवति वा इति भ्रमः मास्तु। यदि जयः भवति चेत् पृथ्वीम् अनुभविष्यसि। यदि अजयः भवति तर्हि स्वर्गं प्राप्स्यसि। अतः तत्र चिन्ता मास्तु इति तत्र उच्यते। अतः निश्चिन्तय तत्र युद्धं कर्तुम् अहं युद्धं करोमि इति निश्चयं कृत्वा भवान् युद्धं करोतु इति तत्र उच्यते। अत्र एकवारं शाङ्करभाष्यं पश्यामः चेत् हतो वा प्राप्स्यसि स्वर्गम् अतः सन् स्वर्गं प्राप्स्यसि। जित्वा वा इति कर्णादीन् शूरान् जित्वा वा भोक्ष्यसे महीम्। अत्र अनुभविष्यसि महीम् अनुभविष्यसि। उभयता अपि तव लाभः एव इति अभिप्रायः। You are getting benefit in either ways. And यतः एवं तस्मात् अतः उत्तिष्ठ उत्थानं कुरु कौन्तेय
युद्धाय कृतनिश्चयः। अत्र कृतनिश्चयः इत्यस्य अर्थः जेष्यामि अत्र शत्रून् जेष्यामि अथवा मरिष्यामि वा। शत्रून् जेष्यामि अथवा शत्रुभिः मरिष्यामि वा इति निश्चयं कृत्वा इति अर्थः। तत्र युद्धं स्वधर्मः इत्येवं युद्धमानस्य उपदेशमिमं शृणु। Okay, this is a Purvapitaka for next one. So अत्र तात्पर्यं किम् उच्यते? कथमपि तव लाभः एव भवति, उभयता अपि तव लाभः एव, स्वर्गः भवति अथवा पृथ्वीः भवति। अतः अहं जेष्यामि अथवा मरिष्यामि इति निश्चयं कृत्वा युद्धं कुरु इति तत्र उच्यते। So this actually completes this particular prakarana, that is the 7 shlokas which talk about dharma and adharma. अतः अत्र किम् उच्यते? अधर्मदृष्ट्या अपि युद्धत्यागः न करणीयः, अत्र शोकः न करणीयः इति तत्र उच्यते। So he just says, this is where Krishna directly answers Arjuna's question. So Arjunah vadati adau aham पापमेव प्राप्स्यामि इति सः उक्तवान्, द्विवारम् उक्तवान्। अत्र पापं नैव भवति, यदि भवान् पलायनं करोति तदानीमेव पापं भवति, अकीर्तिः भवति। अतः अत्र युद्धकरणं श्रेयः इति उच्यते प्रथमम्। द्वितीयं तत्र जयः भवति वा अजयः भवति वा इति तेन पृष्टं। ततः पुनः तत्र चिन्ता मास्तु, उभयतापि तव लाभः एव भवति, अतः युद्धं कुरु इति अत्र अग्रे उच्यते। So these 7 shlokas are the तात्पर्यम् अत्र तु स्वधर्मकरणमेव अत्र तात्पर्यं वस्तुतः। अतः स्वधर्मं कुरु इति अत्र उच्यते। अस्तु। Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you are interested, you can also join these live sessions using the link given in the description. If you like, you can also share this video with others and subscribe to this channel. धन्यवादः। वयं पुनः मिलिष्यामः।